सरसवचसां वीची वीची भवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनो भवजित्वरे। जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितम्। भ्रमरितसरित्कूलो नीलोत्पलप्रभया भय नतजनतमः खण्डी तुण्डीरसीं निविजृम्भते। अचलतपसामेकः पाकः प्रसूनसरासनप्रतिभटमनोहारी नारीकुलैकशिखामणिः। मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्थापिञ्छाभास्तमः परिपन्थिनः। कुचभरनताः कुर्युर्भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्चीभाज कपालिमहोत्सवाः। कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडाचूडालकुन्तलबन्धुराः। रुचिररुचिभिस्तापिञ्छश्री प्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः। कलितरतयः काञ्चीलीला विधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः। कुशलविधये भूयासुर्मे कुरङ्गविलोचनाः कुसुमविशिखाराते रक्ष्णां कुतूहलविभ्रमाः।